प्रतिपदा तिथि का यह मंत्र बजाते ही भूत प्रेत और शत्रु की शक्ति को हनुमान जी का तेज निगल जाएगा। अगर आपके जीवन में कोई विद्वेष रखने वाला शत्रु, भयंकर तांत्रिक अभिचार या कोई अदृश्य बाधा आपकी शांति को नष्ट कर रही है, तो आज प्रतिपदा की इस नई शुरुआत पर हम एकादश मुखी हनुमान जी के उस भीषण विग्रह स्वरूप को जागृत करने वाले मंत्र का पाठ करेंगे, जिसके जागृत होते ही हर बुरी शक्ति का अंत निश्चित हो जाता है भक्तों, क्योंकि यह 11 मुखी हनुमान जी का महाशक्तिशाली तिरोधान मुखधारी मंत्र है। इसका सीधा अर्थ है कि प्रतिपदा की तिथि जब नई ऊर्जा का संचार करती है, तब हनुमान जी का यह स्वरूप सक्रिय होकर आपके शत्रुओं के सामर्थ्य और उनकी बुरे षड्यंत्रों को झर से उखाड़ फेंकता है। इस प्रचंड शक्ति के पीछे एक अत्यंत गुप्त तांत्रिक सत्य छिपा है भक्तों। शास्त्रों में प्रतिपदा को वृद्धि और आरंभ की तिथि माना गया है। जब हनुमान जी ने पाताल लोक में अहिरावण के तांत्रिक चक्रव्यूह को तोड़ा था, तब उन्होंने अपने एकादश मुखी स्वरूप से उन सभी अदृश्य शक्तियों को एक ही बार में ग्रस लिया था जो भगवान राम के मार्ग में रुकावट डाल रही थी। हनुमान जी का यह स्वरूप शत्रु की मति और संकल्प को वहीं स्तंभित कर देता है, जिससे शत्रु की अपनी ही चालें उस पर भारी पड़ने लगती हैं। यही वह शक्ति है जहां शत्रु का वार, शत्रु का यंत्र और उसकी हर नकारात्मक योजना हनुमान जी की हुंकार से दिशा बदलकर स्वयं उसी का सर्वनाश कर देती है। इसीलिए इन्हें अमित प्रतापी कहा जाता है, क्योंकि वे काल बनकर शत्रु के अहंकार को निगल जाते हैं और भक्त के मनोरथों को पूर्ण करते हैं। अगर आप भी अज्ञात शत्रुओं, तांत्रिक बाधाओं और बुरी प्रवृत्तियों से जीवन भर मुक्त रहना चाहते हैं, तो आप प्रतिपदा के इस पावन अवसर पर 11 मुखी हनुमान जी का ध्यान करें और इस मंत्र उच्चारण पाठ को बजाकर संख्या के अनुसार पूरा 108 बार सुनिए और हनुमान जी से अपने परिवार की सुरक्षा और शत्रुओं के दमन की विनती कीजिए। पाठ शुरू होते ही हनुमान जी आपकी रक्षा का अभेद्य वज्र कवच बनाना प्रारंभ कर देंगे भक्तों, क्योंकि यह अत्यंत प्रभावशाली और चमत्कारी मंत्र है। सच्ची श्रद्धा भाव से पूरा श्रवण करें। स्फेम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु। अभिज्ञात अहितं विघ्नकारिणीं गतिं च सर्वतः अस्तम्भय अस्तम्भय। मम मनोरथं पूरय पूरय वज्रपञ्जरेण मम सर्वतः रक्षां कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय। अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस। शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु। अभिज्ञात अहितं विघ्नकारिणीं गतिं च सर्वतः अस्तम्भय अस्तम्भय। मम मनोरथं पूरय पूरय वज्रपञ्जरेण मम सर्वतः रक्षां कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय। अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस। शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु। अभिज्ञात अहितं विघ्नकारिणीं गतिं च सर्वतः अस्तम्भय अस्तम्भय। मम मनोरथं पूरय पूरय वज्रपञ्जरेण मम सर्वतः रक्षां कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय। अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस। शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु। अभिज्ञात अहितं विघ्नकारिणीं गतिं च सर्वतः अस्तम्भय अस्तम्भय। मम मनोरथं पूरय पूरय वज्रपञ्जरेण मम सर्वतः रक्षां कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय। अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस। शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु। अभिज्ञात अहितं विघ्नकारिणीं गतिं च सर्वतः अस्तम्भय अस्तम्भय। मम मनोरथं पूरय पूरय वज्रपञ्जरेण मम सर्वतः रक्षां कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय। अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस। शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु। अभिज्ञात अहितं विघ्नकारिणीं गतिं च सर्वतः अस्तम्भय अस्तम्भय। मम मनोरथं पूरय पूरय वज्रपञ्जरेण मम सर्वतः रक्षां कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय। अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस। शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु। अभिज्ञात अहितं विघ्नकारिणीं गतिं च सर्वतः अस्तम्भय अस्तम्भय। मम मनोरथं पूरय पूरय वज्रपञ्जरेण मम सर्वतः रक्षां कुरु कुरु स्वाहा। स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। हेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अभिज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फेम हम गकौम तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ स्फें हं गकौं तिरोधान मुखधारिणे भीषण विग्रहाय अमित ओज प्रतापाय एकादश शीर्षाय सर्वभक्षक रूपिणे मम सर्व विद्वेषिणः सर्व अहित चिंतकान् शत्रु पक्षीय सकल सामर्थ्यम विदीरय विदीरय अदृश्य कृत्या बाधाम तांत्रिक अभिचारम कुदृष्टि जालम च तत्क्षणम ग्रस ग्रस शत्रु मतिम शत्रु पराक्रमम शत्रु संकल्पान समूलम उच्चाटनम कुरु कुरु अविज्ञात अहितम विघ्न कारिणीम गतिम च सर्वतः अस्तंभय अस्तंभय मम मनोरथम पूरय पूरय वज्र पंजरेण मम सर्वतः रक्षाम कुरु कुरु स्वाहा। सही कर्म करते हुए जो भी भक्त इस मंत्र पाठ को 108 दिन तक नित्य दिन एक बार श्रवण करेंगे, उनका जीवन हनुमान जी हमेशा शत्रु बाधा से मुक्त रखेंगे। भक्तों, वीडियो को लाइक शेयर करें और चैनल को सब्सक्राइब करके इस दरबार की घंटी को जरूर बजाएं। धैर्य और पूर्ण विश्वास रखें, संकट मोचन हनुमान आपकी हर प्रकार के शत्रु बाधा को शीघ्र समाप्त करेंगे।